धूपमाग्रापयामि साक्षात् धूपं दर्शयामि। आदित्यानाग्रेन्द्र श्रीपादेवताभ्यः योगिनी देवताभ्यः सर्वतोपद्रमण देवताभ्यः श्री महाकाली महासरस्वती महालक्ष्मी चंडी प्रदेतावैत मंडपस्य देवताभ्यः वस्त्रं समर्पयामि। वस्त्रं लेंगे वस्त्रं समर्प्य उपवीतम्। आदित्यानाग्रेन्द्र श्रीपादेवताभ्यः योगिनी देवताभ्यः सर्वतोपद्रमण देवताभ्यः श्री महाकाली श्री महासरस्वती श्री महालक्ष्मी चंडी परदेवता आवाहित मंडपस्य देवताभ्यः उपवीतं समर्पयामि। ध्यायामि ध्यानं समर्पयामि। आदित्यादि श्री महाकाली महासरस्वती महालक्ष्मी चंडी परदेवता गन्धं समर्पयामि। समुद्रस्य गृहाय मे गन्धद्वारान् दुरादर्शान् तमुष्टाङ्गर्षिणीम् ईश्वरेकं सर्वभूतानां दामपोयसीं गन्धद्वारान् दुरादर्शान् तमुष्टाङ्गर्षिणीम् ईश्वरेकं सर्वभूतानां दामपोयसीम्। आयनेते परायण धूर्वारच्च पुष्पिणी अद्रच्च पुण्डरीकानि अवेतु पद्मासनस्थं विकसिता वदनं पद्मापत्रिदाक्षिं हेमभालं पितृवस्त्रं करलीकतल संध्यमा पद्मं वरं सर्वालङ्कयुक्तं सततमाभयङ्करं भक्ता प्रभावनीं श्रीविद्याशान्तमूर्तिं सकलसुरतिं सर्वपितं ॐ ह्रीं ह्रीं क्लीं चामुण्डविच्चे श्री महाकाली महालक्ष्मी सरस्वती देवताभ्यो नमः। ध्यायामि क्षीरोधारण सम्भूते कमले कमलालये सुस्थिरो भवेगेहे संस्कृते ॐ ह्रीं ह्रीं क्लीं चामुण्डविच्चे श्री महाकाली महालक्ष्मी सरस्वती परदेवता नमस्कारं समर्पयामि। नमस्करोमि परदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि। सर्वमंगलमांगल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यंबके देवी नारायण नमस्तुते। ओम हिरण्यवर्णां हरिणीं सुवर्णरहितश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मम हवं ताम् अवा।